इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेल जी, अजमेर, राजस्थान। ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमरुते भगवते श्रीमते पवित्र तल्जनुचति स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्माप्तान् सर्वार्थ सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। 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 सकल भुवननाथम तब जिनेन्द्रम सुरेन्द्रै रविशमाप्तम स्नातकम स्नाप्य यद्विश्वारामिन्द्रा प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिनिस्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिनिस्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिनिस्नापमिति स्वाहा। ॐ ह्रीं रं सुगन्धित बप्पु विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। जलेन स्नापयामि स्वाहा। ॐ ह्रीं रं श्वेतरहित विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं मलमूत्ररहित विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। जलेन स्नापयामि स्वाहा। ॐ ह्रीं रं हितमित वचन सहित विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं अतुलबल विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। जलेन स्नापयामि स्वाहा। ॐ ह्रीं रं श्वेत रक्त विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। जलेन स्नापयामि स्वाहा। ॐ ह्रीं रं अष्टाधिक सहस्र लक्षण विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। जलेन स्नापयामि स्वाहा। ॐ ह्रीं रं समचतुर संस्थान विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं वज्रवशम नारद सहनन विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं सुवीक्षिता विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं आकाश गमन विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं चतुर्मुख विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं दया दृष्टि विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं उपसर्ग रहित विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं कबलाहार रहित विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं संपूर्ण कला विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं नक्केश वृद्धिरहित विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं अपलक दृष्टि विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं छाया रहित विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। जलेन स्नापयामि स्वाहा। ॐ ह्रीं रं सर्वभाषा विशेषणयुक्त श्री मुनीश्वतनाथ जलेन जिनेन्द्राय नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं मैत्री भाव विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं दिशा निर्मलता विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। जलेन स्नापयामि स्वाहा। ॐ ह्रीं रं निर्मल आकाश विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं सर्व ऋतु फलित विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं निर्मल भूमि विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं स्वर्ण कमल विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं सुगंधित पवन विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं जय ध्वनि विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। जलेन स्नापयामि स्वाहा। ॐ ह्रीं रं गंधोदक वृष्टि विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं कंटक भूरहित विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं पंच आश्चर्य विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। जलेन स्नापयामि स्वाहा। ॐ ह्रीं रं धर्म चक्र विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय जलेन नमः। स्नापयामि स्वाहा। ॐ ह्रीं रं अष्टमंगल विशेषणयुक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम अशोक वृक्ष विशेषणयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम सिंहासन विशेषणयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम भामंडल विशेषणयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम छत्रत्रय विशेषणयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम चतुष्षष्टि चामर विशेषणयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम पुष्प वृष्टि विशेषणयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम दुंदुभि विशेषणयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम दिव्य ध्वनि विशेषणयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं अनंत ज्ञान विशेषणयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं अनंत दर्शन विशेषणयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं अनंत सुख विशेषणयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं अनंत बल विशेषणयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं अवधि ज्ञान बुद्धि हृदयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम मने प्रज्ञान बुद्धि हृदयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम केवल ज्ञान बुद्धि हृदयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम बीज बुद्धि हृदयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम कोष्ठ बुद्धि हृदयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम पदानुसारणी बुद्धि हृदयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम सभिन्न स्रोतत्व बुद्धि हृदयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम दूर स्वादित्य बुद्धि हृदयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम दूर स्पर्शत्व बुद्धि हृदयुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम प्राप्ति विक्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम पराक्रम विक्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम ईशत्व विक्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम भाषित्व विक्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं अप्रतिघात विक्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं अंतर्ध्यान विक्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम कामरूप विक्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम नवस्थलगामिचाणिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम जल चारण क्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम जंघाचारण क्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम फल पुष्पत्र चारण क्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम अग्निधूम चारण क्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम मेघधाराचारण क्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम तंतु चारण क्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम ज्योतिष चारण क्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम मरुच्चारण क्रियानिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम उग्र तपरिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम दीप्त तपरिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम तप्त तपरिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम महातपरिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम घोर तपरिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम घोर पराक्रम तपरिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम घोर ब्रह्मचर्य तपरिद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम मन वचन काय त्रियुग हृद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम अमृष औषधियुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम छैल औषधियुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जले पुष्पामति ॐ ह्रीं स्वाहा। मरम जल औषधियुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम मल्ल औषधियुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम विप्रस औषधियुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम सर्व औषधियुक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम मुख निर्विसृद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम दृष्टि निर्विसृद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम आसि विसृद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं मरम दृष्टि विसृद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। पुष्पामति स्वाहा। ॐ ह्रीं श्रीं। क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं सं शं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमो ऋते भगवते श्रीमद् जय जय दय दय पच पच पाचय पाचय ॐ नमो रं झं झिं छिं हं श जं वं ह्रा या शा छां छीं छूं छे छै छों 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 छं छा छीं ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमो ऋते भगवते श्रीमते ठाट। अस्माकं भारतवर्ष में जितने आचार्य मुनि आरिका छुल्लक छुल्लिका संघ है, समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहायुष्माकं कार्यसिद्धार्थम सर्वगुणार्थम श्रीमद्भगवत अर सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान संजीव जी, श्रीमती मंजू जी, श्रीमान संयम जी, हिमांशी जी, सृजन जी, समस्त वसल परिवार, छतरपुर निवासना पूरे परिवार सुख शांति समृद्धि आरोग्यता की मंगलमय शुभकामना। श्रेष्ठ अनुराग जैन, सपना जैन, हर्षित जैन, कृतिका जैन, चौधरी परिवार, दमोह निवासना पूरे परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ आकाश जैन जन्मदिन की बहुत बहुत मंगलमय शुभकामना। जिनेन्द्र जी, सुषमा जी, रश्मि जी, जितेश जी, प्रियंका जी, काव्या जी, आकांक्षा जी, जिनेश जी, मनीष जी, अलका जी, आर्यमन जी, बोहरा परिवार कलकत्ता के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ अनिल कुमार जी, श्रीमती गुणमाला जी जैन, नवीनी जैन जन्मदिन की बहुत बहुत शुभकामना। पल जैन, दिनेश जैन, सुनील जैन, अंतिम जैन, विनायका परिवार, चंद्रावती गंज उज्जैन निवास अर्पण जी, आयुषी जी, पुण्य जी, काला परिवार, धार निवासना कैलाश जैन, समस्त परिवार। श्रेष्ठ सोमचंद जी, श्रीमती पुष्पा जी, संजीव जी, स्मिता जी, राजीव जी, राखी जी, विनीत जी, संगीता जी, सिद्धार्थ जी, बाहुली जी, चारित्र जी, पुलक जी, खुशी जी, मौली जी, भव्य जी, लकी बुगडे परिवार ललितपुर के लिए बहुत बहुत मंगलमय शुभकामना। श्रावक श्रेष्ठ कमला देवी जी, खेमराज जी, अभिषेक जी जैन, बाकलीवाल परिवार, गायत्री नगर ब्यावर के लिए बहुत बहुत मंगलमय शुभकामना। कुशलता जी, मीनाक्षी जी, ताराबेन जी, समस्त परिवार बांसवाड़ा भागीदौरा के लिए मंगलमय शुभकामना। संकेत जी, सुकेश जी, संभव जी, सुभज जी, निर्मल जी, चक्रेश जी, पटनावाला परिवार सागर के लिए मंगलमय शुभकामना। बिमला देवी जी, शांतिलाल जी, पाटनी भीर वाले समस्त परिवार अजमेर निवासना। बिमला देवी जी पत्नी पदमचंद जी जैन, भीलवाड़ा निवास परिवार शुभकामना। ममता जी जैन, गुवाहाटी आसाम परिवार के लिए मंगलमय। सालभद्री जैन, श्रीमती पूनम जी, अर्पित जी, श्रीमती निधि जी, मुकुल जी, अस्सर जी, प्रियांशी जी, समस्त परिवार गाजियाबाद निवासना। श्रीमती मोनिका जी, किस्मती में संजय जी, शुभम जी, मेहतिया परिवार, संजय स्टील परिवार अजमेर के लिए बहुत बहुत मंगल शुभकामना। धर्मेंद्र जी, मनोज जी, दीपेन जी, अमित जी, समस्त परिवार सागर के लिए बहुत बहुत मंगलमय शुभकामना। श्री शांति भट्टारक पाद प्रसादा सद्धर्म श्री बलायु आरोग्यैश्वर अभिवृद्धिरस्तु सद्धर्म स्वस्य परस्वर्ग प्रसन्तुना। ओम ऋषवाद श्री वर्धमान पर्यंत चतुर्विंशति भगवंता सर्वज्ञ परमंगल नाम दया समस्त शांतिहारा परिवार मित्र सिद्धिं तन्वन्तु सद्धर्म कार्य मित्र सिद्धिं प्रच्छन्तु नः। ओम नमरते भगवते श्रीमते श्रीमत् पासितंकराय श्रीमद् रत्नतिरूपाय दिव्य तेजमूर्तये प्रभामंडल मंडिताय द्वादश गण सतानन चतुष्टय सहिताय समोसरण केवल ज्ञान लक्ष्मी सुभिता अष्टादश षट चत्वारि गुण सहिताय परमेष्टि परम परिताय सम्यक ज्ञान स्वयं वे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमयी व्याप्ताय अनंत संसार चक्र परिवर्तनाय अनंत ज्ञान दर्शन विसुखदाय त्रिलोक वसंकराय सत्य ज्ञानाय ब्रह्मणद भरत फणा मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोप सर्ग विनाशनाय घाती कर्म शंकराय अजराय अस्माकं श्रावक श्रेष्ठ श्रीमान संजीव जी, श्रीमती मंजू जी, संयम जी, हिमांशी जी, सृजन जी, समस्त बासल परिवार छतरपुर के लिए मंगलमय शुभ परिवार सुख शांति समृद्धि आरोग्यता की मंगलमय शुभकामना। श्रावक श्रेष्ठ श्रीमान अनुराग जी, श्रीमती सपना जी, हर्षित जी, कृतिका जी, चौधरी परिवार दमोही के लिए मंगलमय शुभ परिवार सुख शांति समृद्धि शुभकामना। आकाश जैन जन्मदिन की बहुत बहुत मंगलमय शुभकामना। जिनेन्द्र जी, सुषमा जी, रश्मि जी, जितेश जी, प्रियंका जी, काव्या जी, आकांक्षा जी, जिनेश जी, मनीष जी, अलका जी, आर्यमन जी, भोरा परिवार कलकत्ता के लिए शुभकामना। श्रेष्ठी सोमचंद जी, श्रीमती पुष्पा देवी जी, संजीव जी, श्रीमती स्मिता जी, राजीव जी, श्रीमती राखी जी, विनीत जी, श्रीमती संगीता जी, सिद्धार्थ जी, श्रीमती सिद्धार्थ जी, बाहुबली जी, चारित जी, पुलक जी, खुशी जी, मौली जी, भव्या जी, समस्त लकी डे परिवार ललितपुर के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ अनिल कुमार जी, श्रीमती गुणमाला जी, नवीनी जैन जन्मदिन की मंगलमय शुभकामना। पल जैन, दिनेश जैन, सुनील जैन, अंतिम जैन, विनायक अब्रा, चंद्रावतीगंज उज्जैन के लिए शुभकामना। अर्पण जी, आयुषी जैन, पुण्य जैन, काला परिवार धार निवास कैलाश जी, समस्त परिवार के लिए मंगलमय शुभकामना। श्रेष्ठी कमला देवी जी जैन, खेमराज जी, अभिषेक जी, बाकलीवाल परिवार गायत्री नगर जयपुर के लिए व्यापार के लिए शुभकामना। खुशलता जी जैन, मीनाक्षी जी, ताराबेन जी, बागीदौरा बांसवाड़ा के लिए शुभकामना। संकेत जी, सुकेश जी, संभव जी, सुब्रत जी, निर्मल जी, चक्रेश जी, पटनावाला परिवार सागर के लिए शुभकामना। विमला देवी जी, शांतिलाल जी, पाटनी परिवार भीरवाले के लिए मंगलमय शुभकामना। विमला देवी जी जैन पत्नी पदमचंद जी जैन, समस्त परिवार भीलवाड़ा के लिए शुभकामना। ममता जी जैन, गुवाहाटी आश्रम के लिए शुभकामना। साल भद्र जी, श्रीमती पूनम जी, अर्पित जी, श्रीमती निधि जी, मुकुल जी, असर जी, प्रियांशी जी, समस्त गाजियाबाद परिवार शुभकामना। श्रीमती मोनिका जी, श्रीमती जैन की स्मृति में संजय जी, शुभम। शुभम जी, समस्त मेहतिया परिवार, संजय स्ट्रीट परिवार के लिए मंगल शुभकामना। धर्मेंद्र जी, मनोज जी, दीपेन जी, अमित जी, समस्त परिवार बर्णी कॉलोनी सागर के लिए मंगल में, समस्त तीर्थ रक्षक, समस्त गोरक्षक, समस्त विधानकर्ता, समस्त मंदिर कर्ता, मंदिर निर्माण परिवार के लिए मंगल। जिनका जन्मदिन के लिए शुभकामना, जिनकी विवाह वर्षगांठ उनके लिए शुभकामना। किसी परिवार को रोगी दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य लाभ की मंगल में शुभकामना। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शानदार देखते हैं, समस्त परिवार के लिए मंगल में शुभकामना। व्याधिम घिनंतो, व्याधिम घिनंतो, व्याधिम घिनंतो। श्री जिन अभिषेक सेवका नाम सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा सिद्ध दुष्कर्मशाय दिव्य तेज मूर्तये नमः। श्री शांतिनाथ शांति कराय, सर्व विघ्न विनाशनाय, सर्व उपद्रव विनाशनाय, सर्पर्क छद्र विनाशनाय, सर्वरिष्ट शांति कराय। ओम राम ह्रीं ह्रूं रम रास्य औसनम मम सर्व विघ्न शांतिम कुरु कुरु सतुष्टिम कुरु कुरु सपुष्टिम कुरु कुरु स्वाहा। मम कामम रति कामम वली कामम क्रोधम पापम वैरम च अग्नि वायु भयम सर्व शत्रु विघ्नम सर्वोपसर्गम सर्व विघ्नम राज भयम सर्व चोर दुष्ट भयम सर्व सिख सिंगादि भयम सर्व ग्रह भयम सर्व दोष व्याधिम डामरम च सर्व परमंत्रम सर्व आत्मघातम परघातम च सर्व शूल रोगम कुक्षि रोगम अक्षि रोगम शिरो रोगम जर रोगम हृदय रोगम मधु रोगम कर्ण रोगम फंगस रोगम कैंसर रोगम लंपी रोगम समस्त रोगम च सर्व नरमारिम सर्व गजस्सुगो महिष्मारिम सर्व वासधान विचतो गुल पत्र पुष्प फलमारिम सर्व राष्ट्रमारिम सर्व क्रूर वैताल साकनी डाकनी भयानी सर्व वेदनियम सर्व मोहनियम सर्व वासमारिम। अस्माकं श्रावक श्रेष्ठ श्रीमान संजीव जी, श्रीमती मंजू जी, संयम जी, हिमांशी जी, सृजन जी, समस्त वात्सल परिवार छतरपुर के लिए बहुत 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 मंगलमय शुभकामना। श्रेष्ठ श्रीमान अनुराग जी, सपना जी, हर्षित जी, कृतिका जी, जैन चौधरी परिवार दमोह के लिए शुभकामना। आकाश जैन जन्मदिन की बहुत बहुत मंगलमय शुभकामना। जनेन्द्र जी, सुषमा जी, रश्मि जी, जितेश जी, प्रियंका जी, काव्या जी, आकांक्षा जी, जनेश जी, मनीषा जी, अलका जी, आर्यमन जी, भोरा परिवार कलकत्ता के लिए शुभकामना। श्रेष्ठ अनिल कुमार जी, श्रीमती गुणमाला जी जैन, नवनी जैन जन्मदिन की मंगल शुभकामना। पल जैन, दिनेश जैन, सुनील जैन, अंतिम जैन, विनायक परिवार चंद्रवती गंज जैन के लिए शुभकामना। अर्पण जी, आयुषी जी, पुण्य जी, काला परिवार धार के लिए बहुत बहुत मंगल। कैलाश चंद जी पर शुभकामना। श्रेष्ठ सोमचंद जी, श्रीमती पुष्पा जी, संजीव जी, स्मिता जी, संजीव जी, राखी जी, विनीत जी, संगीता जी, सिद्धार्थ जी, बाहुली जी, चंद जी, पुलक जी, खुशी जी, मौली जी, भव्य जी जैन, बाकी लकी परिवार ललितपुर के लिए बहुत बहुत मंगल। समति रक्षा समत गौरक्षा विधानगत वारे शुभकामना। अशुभ करंजन दुखानी, अशुभ करंजन दुखानी, अशुभ करंजन दुखानी, दुष्ट धन कथान मंत्र तंत्र दृष्टि मिष्टि छल छद्र दोषान सर्व दुष्ट देव दानव वीर नहा संयोग निकर दोषान सरष्टकुली नाग जनित विस्मयानि पर स्थावर जंगम वृश्चिक सर्पादि कर दोषान सर सिंहपत के दोषान पर शत्रुमाटन विद्वेषन मोहन वसी कर दोषान। ओम ह्रीं असभ्य श्री दिगंबर जन ज्ञानोदिति छित नारेल से प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाण ज्ञान सन संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौर शांति पूरा पूरा सर जीवानंदनम सर जनानंदनम सर भव्यानंदनम सर गोकुलानंदनम सर राजानंदनम सर ग्राम नगर खेट करबट मट्ट पत्तन सम्मानंदनम सर्वानंदनम कुरु कुरु स्वाहा। यस् सुखम त्रिश्लोकेषु व्याधि वृषम वर्जितम अभ्यम छरोगे शस्त्रस्तु विधेयते। श्री शांतिरस्तु, श्रीमस्तु, जयोस्तु, नित्यम आरोग्यमस्तु। अस्माकं श्रावक श्रेष्ठ श्रीमान संजीव जी, श्रीमती मंजू जी, संयम जी, हिमांशी जी, सृजन जी, समस्त वात्सल परिवार छतरपुर के लिए मंगलमय, समस्त शांतिहारा परिवार के लिए मंगलमय शुभकामना। तुष्टिरस्तु, पुष्टिरस्तु, समृद्धिरस्तु, कल्याणमस्तु, सुखमस्तु, अभिवृद्धिरस्तु, दीर्घायुरस्तु, कुल गोत्र धनधानी सदा संतु, सद्धर्म श्री बल आयु आरोग्य ऐश्वर अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं मरमस्वथनाथ विद्यायण भरंताणं ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। आयुर्बल्ली विलासम सकल सुख फरेदल्पम धीरम वीरम सर्वचित कीर्तिम सिद्धिं वृद्धिं समृद्धि प्रतिदुच्चै प्रतापम कांतिं शांति समाधि वृद्धता जगत्मा मुत्वाम शांतिधारा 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 संपूजिकानां प्रतिपालकनामितीन्द्र समान तपोधनानं देशस्य राष्ट्रस्य पुरस्य राज्ञ करोतु शांति भगवत जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान।